नमः। ॐ कालाय नमः। ॐ महाकालाय नमः। ॐ मुक्तते नमः। ॐ नित्याय नमः। ॐ वीरभद्राय नमः। ॐ सुरक्षाय नमः। ॐ गणेशे नमः। ॐ भक्तये नमः। ॐ महादेवाय नमः। ॐ भगते नमः। ॐ देवाय नमः। ॐ सूर्ये नमः। ॐ एकाय नमः। ॐ नीलकण्ठाय नमः। ॐ श्रीकण्ठाय नमः। ॐ पदाग्ने नमः। ॐ आनन्दाय नमः। ॐ सूक्ष्माय नमः। ॐ भक्तवन्दवे नमः। ॐ परमाय नमः। ॐ परमेशाय नमः। ॐ पादद्वाराय नमः। ॐ परशक्ते नमः। ॐ भगवते नमः। ॐ विश्वमूर्तये नमः। ॐ विष्णुघात्याय नमः। ॐ विष्णुक्षेत्राय नमः। ॐ पादवे नमः। ॐ विपत्याय नमः। ॐ किराताय नमः। ॐ महामुख्याय नमः। ॐ सम्पदे नमः। ॐ भैरवाय नमः। ॐ शरण्याय नमः। ॐ अगाभैरवभूमिने नमः। ॐ नरसिंहशत्रे नमः। ॐ कामकालाय नमः। ॐ पुरये नमः। ॐ विष्णुमान्तकारिणे नमः। ॐ त्र्यम्बराय नमः। ॐ महेशाय नमः। ॐ शिवविष्ठाय नमः। ॐ गणेशे नमः। ॐ मृत्युञ्जयाय नमः। ॐ नमः। ॐ अरण्याय नमः। ॐ महाप्रपन्नाय नमः। ॐ शिवाय नमः। ॐ प्रपन्नपार्थिविने नमः। ॐ त्रिगुणाय नमः। ॐ त्रिशूलाय नमः। ॐ गुणातीयाय नमः। ॐ शिवने नमः। ॐ चन्द्रवार्थिविने नमः। ॐ शुद्धाय नमः। ॐ सूक्ष्माय नमः। ॐ पुक्कतिसवरागिरे नमः। ॐ वरागिरे नमः। ॐ परमाय नमः। ॐ विगराय नमः। ॐ सर्वकारणदेवीये नमः। ॐ कपाली नमः। ॐ कारणाय नमः। ॐ पतये नमः। ॐ पुण्यकीर्तये नमः। ॐ अमोघाय नमः। ॐ अग्निनेत्राय नमः। ॐ लक्ष्मीशाय नमः। ॐ सम्पदे नमः। ॐ कृष्णनागाय नमः। ॐ छठाय नमः। ॐ खट्टिने नमः। ॐ घोरारूपिणे नमः। ॐ देवाय नमः। ॐ देवदेवाय नमः। ॐ भवानीपदये नमः। ॐ अग्रहाराय नमः। ॐ विशोकाय नमः। ॐ वीरत्वने नमः। ॐ सर्वाणि नमः। ॐ कीर्तिवासाय नमः। ॐ पञ्चातदेवीये नमः। ॐ ஏகம்பராய नमः। ॐ चन्द्रान्तमौल्ये नमः। ॐ अत्वरत्नाय नमः। ॐ असापदये नमः। ॐ योगिभोगे नमः। ॐ षट्वाय नमः। ॐ नित्याय नमः। ॐ परमात्मने नमः। ॐ सर्वात्मने नमः। ॐ सर्वात्मने नमः। ॐ काली दुर्गा समेत सर्वेश्वर महादेव महादेवः अखिलाण्डकोटि ब्रह्माण्डनायकः श्री बालजाम्बिका वसिष्ठेश्वर परिवारवदाध्य प्रत्यङ्गिरा सहित सर्वेश्वर राहुकाल अभिषेकमुदाय अष्टोत्तर शतनामाभिलाकऋषे नमो पार्वती पतये। ॐ सानुवेशाय विद्महे। ॐ सार्वेशाय विद्महे। पक्षिराजाय धीमहि। पक्षिराजाय धीमहि। तन्नो सर्व प्रचोदयात्। तन्नो सर्व प्रचोदयात्। நரசிம்மம் உக்கிரம் உடைத்து வந்த நரசிம்மம் சிவம் பரமையாய் பரமசிவம் பரவையாய் எழுந்த என் பூவே எழுந்த என் பூவே அரகர எனச் சொல்லி அரகர எனச் சொல்லி. ஆனந்தமாக்கி ஆனந்தமாக்கி உன்னை உரத்த குரலில் உன்னை உரத்த குரலில் கூவி கூவி அழைப்பேன். கூவி கூவி அழைப்பேன். சாதுவேசா என்று சாதுவேசா என்று சிரம் இரண்டு சிரம் இரண்டு கண் மூன்றும் கண் மூன்றும் கூறிய மூக்குடனே கூறிய மூக்குடனே கரம் நான்காய் கரம் நான்காய் எனைத்தா காத்தருளும் என்னை காத்தருளும் கருணாகரனே கருணாகரனே பரம்பொருளே பரம்பொருளே சரவேசா சரவேசா வாழி வாழியவே. வாழி வாழியவே. ஓம் வீரசரவாய ஓம் சதாசிவாய நமः. ஓம் மகாதேவாய நமः. ஓம் மகாதேவாய நமः. ஓம் ஓம் சூட்சமாய நமः. ஓம் சுலபாய நமः. ஓம் சுதவாய நமः. ஓம் சரவேஸ்வராய நமः. ஓம் சர்வேஸ்வராய நமः. ஹர நம பார்வதீபதையே. ஹர மகாதேவா. பேராயிரம் பரவி வானோரம் ஏந்தும் பெம்மானி பிரிவிலா அடியார்க்கு என்றும் வாராத செல்வம் வருவிப்பானி மந்தீரமும் தந்தீர மருந்துமாகி தீராய் நோய் தீர்த்தல்ல வண்டாத்தன் திருப்புறங்கள் ஈசிலை கை கொண்டு பேராணி புல்லிருக்கும் வேறூரானை போற்றாதவற்ற நாளெல்லாம் நோக்கினேனே இரும்புதலமத்தேனி ஈர்த்து ஈர்த்து என் உருக்கி கருங்குதுரை சுவகலக்கி காட்டினை உன் கழல் வினைகள் உறும்பு உளவிச்சலை நரிகளெல்லாம் பெரும் குதிரை ஆக்கியவாறே அன்றே உன் பேரருளே பாலுக்கு பாலகன் வேண்டி அமுதிட பார்க்கடல் தவிரா மாலுக்கு சக்கர மன்றனுள் செய்தவன் மன்னிகே வந்ததனுள் ஆலிக்க வந்தன வாழ்கின்ற சிற்றம்பலனை இடமாக பாலுக்கு நட்டம் வயல பல்லானுக்கு.